प्रधानमंत्री नरेंद्र मोदी शनिवासरे गुजरातस्य उच्चन्यायालयस्य हीरक जयन्तीमुपलक्ष्ये आयोजितं कार्यक्रमं दृश्यश्रव्योपकरणमाध्यमेन सम्बोधयिष्यति। प्रधानमंत्री उच्चन्यायालयस्य स्थापनायाः षष्ठब्दपूर्त्युपलक्ष्ये स्मारक डाकचीटिकायाः अपि शुभारम्भं विधास्यति। कानिचित् कृषकसङ्घटनानि अद्य सम्पूर्णपिहितार्थं समुद्घोषणाम् अकुर्वन्। राज्यसभायां राष्ट्रपतेः अभिभाषणविषयकचर्चान्तर्गतं सत्तापक्षात् प्रत्युत्तरता कृषिमन्त्रिणा नरेन्द्रसिंहतोमरेण पृष्टं यत् विपक्षः न संसूचयति कृषिविधौ कः दोषः इति। भारतीय जनता पार्टी दलस्य राष्ट्रीयाध्यक्षः जेपी नड्डा वर्यः अद्य पश्चिमबङ्गाले परिवर्तनयात्रायाः शुभारम्भं विधास्यति। नड्डा वर्यः मालदायां फुआरा मार्गात् श्री रवीन्द्रनाथ ठाकुरस्य प्रतिमा मार्गपर्यन्तं मार्गीय वैभवयात्रामपि विधास्यति। देशे कोरोना स्थितौ अनारतं परिष्कारो विधीयते। एकतः सक्रियप्रकरणेषु नैयून्यं समागच्छति, तत्रैव कोरोना सूच्यौषध अभियानमपि द्रुतगत्या प्रवर्तते। देशस्य मुख्यकर्मिणः साम्प्रतं सूच्यौषधं प्राप्नुवन्ति। भारत इंग्लैण्डयोः मध्ये चेन्नईनगरे क्रीड्यमानायाः प्रथमनिकषस्पर्धायाः प्रथमे दिवसे क्रीडासमाप्तौ इंग्लैण्डदलेन प्रथमपर्याये त्रिक्रीडकहानिपुरस्सरं 63,200 धावनाङ्काः समर्जिताः। अभिवादे, अहमस्मि सुरेश चंद्र शर्मा। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमंत्री श्री नरेंद्र मोदी शनिवासरे गुजरातस्य उच्चन्यायालयस्य हीरक जयन्तीमुपलक्ष्य आयोजितं कार्यक्रमं दृश्यश्रव्योपकरणमाध्यमेन सम्बोधयिष्यति। प्रधानमंत्री उच्चन्यायालयस्य स्थापनायाः षष्ठब्दपूर्त्युपलक्ष्ये स्मारक डाकचीटिकायाः अपि समारम्भं करिष्यति। केन्द्रीय विधिन्यायमन्त्री उच्चतम न्यायालयस्य गुजरात उच्चन्यायालयस्य न्यायाधीशाः गुजरातस्य मुख्यमंत्री च अस्मिन् अवसरे समुपस्थिताः भविष्यन्ति। प्रधानमंत्री श्री नरेंद्र मोदी रविवासरे असम पश्चिमबंगालयोः यात्रां विधास्यति। तत्र असौ असमे चिकित्सालयद्वयस्य आधारशिलां विधाय असोममाला कार्यक्रमं समुद्घाटयिष्यति। असोममाला प्रायोजना असमे सोनितपुरजनपदस्य ढेकियाजुल्यां राज्यस्य प्रमुखमार्गैः सामान्यमार्गैः सह सम्मिलिता अस्ति। अस्मात् परं प्रधानमंत्री श्री नरेंद्र मोदी पश्चिमबंगाले हल्दियायाम् अत्यावश्यकपरियोजनाः राष्ट्राय समर्प्य शिलान्यासमपि विधास्यति। राष्ट्रपतिः रामनाथ कोविंदः अद्य कर्नाटके कोडागु जनपदस्य मुख्यालये मेडिकर्यां पूर्वसेनाप्रमुखस्य के.एस्. थिमय्यस्य पैतृकगृहे सनीसाइड इत्यत्र तस्मै समर्पितसंग्रहालयस्योद्घाटनं विधास्यति। अस्य युद्धस्मारकस्य मुख्याकर्षणं पुरातन आयुधानि युद्धास्त्राणि भविष्यन्ति। अत्रैकं युद्धकमपि अस्ति, यस्योपयोगः 1970तमे वर्षे भारतेन पाकिस्तान युद्धे कृतः। संग्रहालये पुरातनानि आयुधानि, कला, पुस्तकानि च संग्रहिष्यन्ते। भारतीय जनता पार्टी दलस्य राष्ट्रीयाध्यक्षः जेपी नड्डा वर्यः अद्य पश्चिमबंगाले परिवर्तनयात्रायाः शुभारम्भं विधास्यति। परिवर्तनयात्रायाः प्रारम्भः नाडिया जनपदात् विधास्यते। पश्चिमबंगालस्य स्वयात्रान्तर्गतं जेपी नड्डा वर्यः मालदा जनपदस्य शाहपुरा ग्रामे 300 कृषकैः सह मध्याह्नभोजनं करिष्यति। सहैव नड्डा वर्यः मालदायां फुआरा मार्गात् श्री रवीन्द्रनाथ ठाकुरस्य प्रतिमा मार्गपर्यन्तं मार्गीय वैभवयात्रामपि विधास्यति। भाजपाध्यक्षः भक्ति आन्दोलनस्य संत चैतन्य महाप्रभवे श्रद्धाञ्जलिमपि समर्पयिष्यति। जम्मूकश्मीरे प्रान्तीयजनानां कृते आनन्ददायी सूचना वर्तते। यः जम्मूकश्मीरक्षेत्रे सम्पूर्णतया उच्चात्मक अन्तर्जालीयसेवा पुनः समारब्धा। जम्मूकश्मीरप्रान्ते उच्चात्मकसेवा इयम् 19-द्विसहस्रात्मक वर्षे 5 दिनाङ्कात् पिहिता कृता आसीत्। राज्यप्रशासनस्य प्रवक्त्रा रोहित कंसलेन ट्वीट माध्यमेन सूचनेयं प्रसारिता।
कृषकाः कृषिविधेयकानां विषये आन्दोलनं कुर्वन्तः सन्ति। केन्द्रीयप्रशासनेन वारं वारं कृषकाः वार्तां मार्गीकृताय समाहूताः सन्ति, परं सम्प्रति कृषकाः वार्ताक्रमाय नोत्सुकाः दृश्यन्ते। तन्मध्ये एव कानिचित् कृषकसङ्घटनानि अद्य सम्पूर्णपिहितार्थं समुद्घोषणाम् अकुर्वन्। एवं च जनवरी 26 तारिकायाः दिल्ली रक्तदुर्गहिंसानन्तरम् उत्पन्नासु अराजकपरिस्थितिषु दिल्ल्यारक्षिबलेन समुचिता सुरक्षाव्यवस्था कृता वर्तते। सहैव अन्तर्जालपटले अपि दिल्ल्यारक्षिबलस्य निरन्तरं निरीक्षणदृष्टिः प्रवर्तते, येन त्रुटिपूर्णासु सूचनासु विरामो भवेत्। राज्यसभायां राष्ट्रपतेः अभिभाषणविषयकचर्चा समाप्ता। सर्वकारः सोमवासरे एतस्याः उत्तरं प्रदास्यति। दिनत्रयं चर्चा प्रावर्तत, यस्याः केन्द्रे कृषकाः आसन्, यत्र विपक्षेण कृषिविधीनां प्रत्यावर्तनवार्ताः समुपस्थापिता। तत्रैव सत्तापक्षेण क्रमिकदृष्ट्या विपक्षस्य सर्वाः आशङ्काः परिसमाधिताः। सत्तापक्षात् प्रत्युत्तरता कृषिमन्त्रिणा नरेन्द्रसिंह तोमरेण पृष्टं यत् विपक्षः न संसूचयति कृषिविधौ कः दोषः इति। भारत सरकार नरेंद्र मोदी जी का नेतृत्व पूरी तरह किसानों के प्रति प्रतिबद्ध है, किसानों के प्रति समर्पित है। किसान आंदोलन के लिए हम लोगों ने लगातार उनको सम्मान देने की कोशिश की है, 12 बार ससम्मान बुलाकर बातचीत की है। एक शब्द भी हमने उनके बारे में इधर उधर नहीं बोला, संवेदनशीलता के साथ विचार किया है। लेकिन हमने ये जरूर कहा है कि आप प्रावधान में कहाँ गलती है, विनम्रता पूर्वक हमारा ध्यान आकर्षित करिए। हमने जो उनकी भावना के अंतर्गत जिन बिंदुओं को चिन्हित किया जा सकता था, उनको भी चिन्हित करके बताया कि हमको आपकी लगती है कि आपको यह शंका है कि एपीएमसी खत्म हो जाएगी, तो हम इस पर विचार करते हैं। एपीएमसी खत्म नहीं होगी। हमने एक के बाद एक उनको प्रस्ताव देने का भी प्रयत्न किया, लेकिन मैंने साथ में यह भी कहा कि अगर हम भारत सरकार किसी भी संशोधन के लिए तैयार है, इसके मायने ये नहीं लगाना चाहिए कि किसान कानून में कोई गलती है। लोकसभायां शुक्रवासरे गतिरोधो यथावत्। कृषि अधिनियमे विपक्षस्य कोलाहले प्रश्नकालः अल्पकालमेव प्रावर्तत। लोकसभाध्यक्ष ओम बिरला विपक्षनेत्री न्यवेदयत् यत् न तस्य कोऽपि प्रभावः अभूत्। अन्ततः सदनस्य प्रक्रिया स्थगिता प्रायः। यः न तु शून्यकालः प्रावर्तत न तु प्रश्नकालः। राष्ट्रपतेः अभिभाषणे धन्यवाद प्रस्तावोऽपि अग्रे प्राचलत्। देशे कोरोना स्थितौ अनारतं परिष्कारो विधीयते। एकतः सक्रियप्रकरणेषु नैयून्यं समागच्छति, तत्रैव कोरोना सूच्यौषध अभियानमपि द्रुतगत्या प्रवर्तते। देशस्य मुख्यकर्मिणः साम्प्रतं सूच्यौषधं प्राप्नुवन्ति, तत्रैव स्वास्थ्यकर्मिभ्यः द्वितीया सूच्यौषधप्रक्रिया प्रदीयते। अपरत्र तृतीयं सर्वेक्षणानुसारं देशे 21% अधिकं जनाः कोरोना संक्रमणेन संक्रमिताः। भारतीय रिजर्व बैंक इत्यनेन यः स्वीय द्विमासिक मौद्रिक नीतिः प्रकटिता। वित्तकोषेण अनेन मौद्रिक ऋणप्रतिशते परिवर्तनं न्यवेधायि। वित्तकोषस्य आधारेण अस्मिन् कार्यवर्षे सकलगृहोत्पादः 10.5 इति भविष्यति अनुमानितं, यः च विश्वे सर्वाधिकम् अभिमन्यते। भारतीय रिजर्व बैंक इत्यस्य प्रमुखप्रबन्धकेन शशिकान्त दासेन मौद्रिक नीतिविषयकाः प्रमुखाः विषयाः प्रकाशिताः। The MPC voted unanimously to leave the policy repo rate unchanged at 4%. The marginal standing facility rate and the bank rate remain unchanged at 4.25%. The reverse repo rate stands unchanged at 3.35%. साम्प्रतं क्रीडावार्ता। भारत इंग्लैंडयोः मध्ये चेन्नईनगरे क्रीड्यमानायाः प्रथमनिकषस्पर्धायाः प्रथमे दिवसे क्रीडासमाप्तौ इंग्लैंड दलेन
प्रथमपर्याये त्रिक्रीडकहानि पुरस्सरं 63-200 धावनाङ्काः समर्जिताः। प्रथमदिवसे क्रीडाप्रारम्भे इङ्ग्लेण्ड्दलेन उत्कृष्टं प्रदर्शनं कृतं, परं मध्ये क्रीडकानां प्रदर्शनं न्यूनगतौ प्रवर्तितं। तन्मध्ये एव जो रूट क्रीडकेन डोम्सी बले इत्यनेन सह मिलित्वा उत्कृष्टं प्रदर्शनं कृतम्। एवं च दलस्य धावनाङ्काः 50-200 अभवन्। इङ्ग्लेण्डस्य दलनायकेन जो रूट इत्यनेन शतकीयप्रदर्शनं कृत्वा दलाय महत्त्वपूर्णं योगदानं प्रदत्तम्। प्रेष्ठाः वार्तावली प्रेक्षकाः, विश्वस्य इयमाद्या दृश्यश्रव्यसंस्कृतसाप्ताहिकी पत्रिका वार्तावली अद्य शनिवासरे सायं 6:00 प्रसारयिष्यते। कार्यक्रमस्यास्य न च शश्वत् प्रतीक्षिणः। नम्रता, विनयता, सत्यता मंदिर ही सिखाते। तो मंदिर भारत में जो है, दुनिया का लोग आते हैं, ये किस तरीका से बना है, ये कैसे ऐसा भव्य मंदिर बना है जिसका अंदर में इतना भावना कारीगर ने किया है। धनादिकं न यायाद् अनर्थत्वम् एतदेव आलक्ष्य अर्थसङ्कल्पपत्रादि प्रस्तुतिर्जायते देशे विदेशेष्वपि प्रतिवित्ताब्दम्। तर्हि विविधप्रकारकं संसारार्थम् उद्भावयितुं परिपश्यामः साप्ताहिकीः इमाः मुख्याः प्रवाहिवार्ताः। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।